श्लोका 37 वृष्णीनां वासुदेवोऽस्मि वृष्णीनां वासुदेवोऽस्मि वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः पाण्डवानां धनञ्जयः पाण्डवानां धनञ्जयः वृष्णीनां वासुदेवोऽस्मि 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 पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः मुनीनामप्यहं व्यासः मुनीनामप्यहं व्यासः कवीनाम् उशना कविः कवीनाम् उशना कविः कवीनाम् उशना कविः मुनीनामप्यहं व्यासः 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 कवीनाम् उशना कविः वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनाम् उशना कविः। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.